ॐ पूर्वष्णमशेषविशिष्टायां श्यां शिवतोषभवदादेव कृतेरूपंशी अस्मिन् शुभदिने शुभशोभनमुहूर्ते भगवत्प्रीत्यर्थे अस्य यजमानस्य सर्वदोषनिवारणार्थे श्रीपुण्याश्रीरक्षावनसूत्रप्रयोगः आचार्यमुखेन अद्य करिष्ये। हरिः ओम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वार्कमिव बन्धनाः मृत्योः मुक्षीयमामृतात्। हरिः ॐ। महावाहयामि स्थापयामि पूजयामि। ॐ महादेवे च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ श्रीं श्रिये नमः। कमले कमलालये प्रसीद प्रसीद। ॐ सप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी प्रणमामि प्रिये राधिका स्वरूपिणी श्रीमती महासुगदाभ्युर्मावाहयामि स्थापयामि पूजयामि। भोः भोः ॐ स्वः ॐ भूर्भुवः श्रीमहासुगदाभ्यो नमः। आवाहयामि स्थापयामि पूजयामि। वाहाय वाहाय तिष्ठ सन्निधि सन्निधि सन्निवस्व सन्निवस्व षण्मुखो भव षण्मुखो भव हृदयाय नमः। कृष्णाश्रयसे स्वाहा गोविन्दाष्टाश्रये गोविन्दनपचावल्लभानेत्राभिमोचितो स्वाहा सर्वदेवताभ्यो नमः। ॐ कमलमुद्रां प्रदर्शयामि देवताभ्यो शङ्खमुद्रां गदामुद्रां पद्ममुद्रां गदामुद्रां प्रदर्शयामि देवताभ्यो नमः। सुप्रीता सुप्रसन्नावृतः भवन्तु। ध्यायामि। ॐ लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवता लोकैकदीपाङ्कुरां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना भव सर्वदा। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुरुत्कमलवासिनी विश्वमाताः क्षीरोददे कमलकोमलगर्भगौरी लक्ष्मी प्रसीदतां नमतां शरण्ये। ॐ क्षीरां भोधिरत्नमण्डमहासौवर्णसिंहासने वामाङ्किसदया प्रसन्नवदनं श्रीकान्तयालिङ्गितं दोर्दण्डाङ्कितशङ्खपङ्कजगदाचक्रैरुदाराश्रियं त्वां नित्यं कलयां सन्मुखः लक्ष्मीशनारायणः। नारायणाय नलिनाय सुलोचनाय नामावशेषितमहाबलवैभवाय नानाक्षराक्षरविधायकजन्मदेशे नाभिप्रलयपुरुषाय नमः परस्मयावायत। वासुदेवाभ्युर्महावाह्यामि स्थापयामि पूजयामि ध्यायामि। घण्टानादं कुर्यात्। हरिः ॐ। देवताभ्यो नमः। सुप्रीता सुप्रसन्ना भवन्तु। पादयोः पाद्यं पादं समर्पयामि। हस्तयोः अर्घ्यं अर्घ्यं समर्पयामि। मुखे आचमनीयमासनं समर्पयामि। गन्धान् धारयामि। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्मिनाथप्रबोधिनीं श्रियं देवीमपह्वये श्रीर्मा देवी जुषतां तां सस्मितां हिरण्यप्राकारामार्धां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं मनसः काममापूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियतामिषः कर्धमेन प्रजा भूता मयि सम्भव कर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्तृधन्तु स्निग्धानि चिक्लेदवस मे गृहे यदेवी मातरग्र श्रियं वासय मे कुले। हरिः ॐ। महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। वायुता शिवांशुदेवताभ्यो नमः। ॐ धूपमाग्रापयामि। पुष्पपुष्पे महापुष्पे या बलिनीर्या अपरा अपुष्पयाश्च पुष्पिणीः बृहस्पतिपधूतास्तान्नो मुञ्चन्तुकं हसः घण्टानादं कुर्यात्। हरिः ॐ। गन्धवत्तमः अग्रे सर्वदेवानां धूपोऽयं प्रयुज्यतां। धूपमाग्रापयामि। दीपं दर्शयामि।